ॐ अथ श्रीविष्णुस्तुतिः बहुदुःखभरोदरकस्तमसोऽग्रतमोधमः नरको नरको वातं मतिमानतिवरदते नरकान्तकपादाब्जपरिचर्यापरान्नरान् विना विनायकाद्यर्चा परोऽप्युच्चतरोरितः पतेत्तत्र न तत्राणं कुर्युस्ते पर्युपासिताः पश्य दृश्यपतद्वन्द्वस्यार्थं न व्यर्थधीर्भव असुरो हि सुरक्लेशकरो नरकनामकः तस्य हन्ता सतां चिन्ता सन्तापाद्यन्तकृन्न किम् विशेषेण घ्नन्ति कार्यं विघ्नास्तेषामधीश्वरः आरब्धशुभकार्याणां विरुद्धस्य हि नायकाः अजामिलो द्विजः पूर्वमतिचक्रामकेन तान् सासुरः कस्य भजकः कुतो वा तत्र चक्रमुः इति चिन्तयतेनापि सन्देहं छिन्धि सन्मते गङ्गासेतु पापभङ्गकरौ कः कुरुते प्रभुः हयाननस्य वाक्षेष्यो नाभिपुत्रः पदार्चकः गुरुरहितस्य भूभङ्गः शिवाय स्यात् सतां सदा वादिराजयति प्रोक्तं स्तोत्रमेतत्पठन् सदा वादे विजयमाप्नोति नाधो याति कदाचन ॐ इति श्रीवादिराजकृता विष्णुस्तुतिः समाप्ता।